राष्ट्रपतेः रामनाथ कोविन्दस्य जमैका यात्रायाः समापनम् अद्य। जमैकायाः अनन्तरं राष्ट्रपतिः सेंट विंसेंट देशस्य यात्रां करिष्यति। राष्ट्रपतिः तत्रस्थ विधानसभायाः अपि करिष्यति यात्रा। कान चलचित्र समारोहे अद्य केन्द्रीय सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः इंडिया पवेलियन इत्येतस्य उद्घाटनं करिष्यति। समारोहस्य उद्घाटन समारोहे केन्द्रीय सूचना प्रसारण मन्त्रिणः अनुराग ठाकुरस्य नेतृत्वे भारतस्य 11 सदस्यानाम् आधिकारिक प्रतिनिधिमण्डलं रक्तास्तरस्य शोभां वर्धितवत्। असम प्रदेशे भीषण जलौघ दुष्प्रभावेन राज्यस्य 20 जनपदेषु प्रायशः 2 लक्षाधिकाः जनाः दुष्प्रभाविताः। जलौघात् प्रायः 6 जनाः मृत्युमुपगताः। कच्छार जनपदे च 6 जनाः लुप्ताः सन्ति। बेंगलुरु नगरे अतिवृष्टिकारणेन विभिन्न स्थलेषु जलस्य एकत्रीकरणस्य स्थितिः समुत्पन्ना। नगरस्य मुख्यमार्गेषु जलैकत्रीकरणेन वाहनानां सञ्चलने समस्याः अभवन्। कर्नाटक तमिलनाडु केरल राज्येषु अपि अतिवृष्टेः भविष्यवाणी। महिला विश्व मुष्टामुष्टि प्रतिस्पर्धाया मालिकायाम् उपान्त्यचक्रस्य कृते स्पर्धा अद्य। भारतीय क्रीडिकाः निकहतः जरीन मनीषा परवीन हुड्डाः च निर्णायकचक्रे स्थानं प्राप्तुं प्रयत्नं करिष्यन्ति। ISSF कनिष्ठ विश्वचषक स्पर्धा मालिकायां भारतीय क्रीडकानां भद्रतरं प्रदर्शनं। मनु भाकर, ईशा सिंह, रिदम सांगवान इत्येतासां दलं 25 मीटर पिस्टल दलीय स्पर्धायां स्वर्णपदकं प्राप्तवत्। IPL स्पर्धा मालिकायाम् अद्य कोलकाता नाइट राइडर्स लखनऊ सुपर जायंट्स इत्यनयोः दलयोर्मध्ये स्पर्धा मुम्बय्यां DY पाटिल क्रीडाङ्गणे समायोजयिष्यते। यह सनराइजर्स हैदराबाद दलेन मुम्बई इंडियंस दलं पराजितम्। अभिवादये, अहमस्मि सत्यप्रिया। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। राष्ट्रपतेः रामनाथ कोविन्दस्य जमैका यात्रायाः समापनम् अद्य। जमैकायाः यात्रानन्तरं राष्ट्रपतिः सेंट विंसेंट देशस्य यात्रां करिष्यति। राष्ट्रपतिः तत्रस्थ विधानसभायाः अपि करिष्यति यात्रा। जमैका देशस्य यात्रारतः राष्ट्रपतिः रामनाथ कोविन्दः स्वीययात्रायाः तृतीये दिवसे तत्रस्थ संसदः सदनद्वयस्य संयुक्तोपवेशनं सम्बोधितवान्। राष्ट्रपतिः उक्तवान् यत् जमैका देशस्य प्रगतौ भारतीय समुदायस्य विशिष्ट योगदानम् अस्ति। Jamaica has welcomed Indians with open arms and given them dignity and respect. As a result, not just politics, but business, music, sports, dress, and food have all witnessed rich Indian presence. It is not only the Indian diaspora and the cultural bonds that bring our two countries together, but our belief in democracy and liberty also binds us together. सममेव राष्ट्रपतिः उक्तवान् यत् शिक्षा प्रौद्योगिक्योः क्षेत्रे जमैका देशस्य सहयोगं भारतं करिष्यति। Jamaica's strategic position in the vicinity of some of the largest global economies and its talented pool of English-speaking youth provide it with an excellent opportunities to become a knowledge highway and benefit from the fourth industrial revolution. India shares Jamaica's Vision 2030 goals of empowering its people and ensuring a secure, cohesive society while becoming a prosperous and sustainable economy. India is ready to partner with Jamaica and share its technical skills, knowledge and expertise which could transform Jamaica's education and businesses. कान चलचित्र समारोहे अद्य केन्द्रीय सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः इंडिया पवेलियन इत्येतस्य उद्घाटनं करिष्यति। कान चलचित्र समारोहस्य उद्घाटन समारोहे केन्द्रीय सूचना प्रसारण मन्त्रिणः अनुराग ठाकुरस्य नेतृत्वे भारतस्य 11 सदस्यानाम् आधिकारिक प्रतिनिधिमण्डलं रक्तास्तरस्य शोभां वर्धितवत्।
भारतीय लोककलाकारः मामे खान इत्येषः कानस्य रक्तास्तरे चलितवान्। असौ प्रथमः भारतीयः लोककलाकारः अस्ति येन एषा उपलब्धिः प्राप्ता। एतस्मिन् प्रतिनिधिमण्डले भारतीयचलच्चित्रजगतः वैविध्यं दृश्यते, यत्र सकलदेशस्य कलाकाराणां सहभागम् अस्ति। एतत् 11 सदस्यात्मकं प्रतिनिधिमण्डलं समारोहस्थले भारतस्य विश्वस्य चलच्चित्रकेन्द्ररूपे स्थापनस्य आकाङ्क्षां प्रकटयति। केन्द्रीयमन्त्रिणा सह आगतेषु 10 सदस्येषु 3 सङ्गीतकाराः, प्रसिद्धाः भारतीयचलच्चित्रनिर्मातारः, अभिनेतारः च सम्मिलिताः सन्ति। एतेषु चलच्चित्रनिर्माता शेखर कपूरः, अभिनेता नवाजुद्दीन सिद्दीकी, सङ्गीतकारः AR रहमानः अपि च सन्ति। अत्र अन्ताराष्ट्रियस्तरे लब्धख्यातिः वर्तमानयुगस्य सङ्गीतकारः ग्रामी पुरस्कारेण वारद्वयं सम्मानितः रिकी केज इत्येषः समकालीनपक्षस्य प्रतिनिधित्वं कृतवान्। सममेव सङ्गीतकारः राजस्थानस्य लोकगायकः च मामे खान इत्येषः भारतीयचलच्चित्रे लोकसंस्कृतेः प्रभावं व्यक्तं कृतवान्। ध्यानास्पदं तथ्यमिदं यत् एतस्य प्रतिनिधिमण्डलस्य अभिनेता R माधवनः, तमन्ना भाटिया, पूजा हेगडेः च सदस्याः सन्ति। वाराणस्यां ज्ञानवापी मस्जिद परिसर प्रकरणे सर्वोच्च न्यायालयः मुस्लिमपक्षाय उपशमं न दत्तवान्। सममेव वाराणसी न्यायालयः न्यायालयस्य मुख्यायुक्तं निष्कासितवान्। सर्वेक्षणस्य प्रतिवेदनं न्यायालयाय प्रदातुं दिनद्वयस्य अतिरिक्तसमयः प्रदत्तः। इदानीं मे मासस्य 19 दिनाङ्के उभौ न्यायालयौ स्वनिर्णयं श्रावयिष्यतः। अत्रान्तरे मंगलवासरे वाराणसीस्थ न्यायालयः ज्ञानवापी परिसरे सर्वेक्षणं कर्तुं न्यायालयस्य मुख्यायुक्तं दिनद्वयस्य समयः प्रदत्तः अस्ति, परं न्यायालयः मुख्यायुक्तम् अजय मिश्राम् एतस्मात् सर्वेक्षणात् निष्कासितवान्। प्रधानमन्त्री नरेन्द्र मोदी IIT मद्रास इत्यस्य संस्थानस्य नेतृत्वे 8 संस्थानैः बहुसंस्थानसहयोगी परियोजनायाः रूपेण विकसितस्य 5G टेस्ट बेड इत्यस्य प्रशिक्षणतन्त्रांशस्य शुभारम्भं कृतवान्। टेस्ट बेड इति प्रशिक्षणतन्त्रांशः अयं भारतीयोद्योगस्य कृते सहायक पारिस्थितिकतन्त्रं सक्षमं करिष्यति। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रोक्तं यत् सुखदास्पदः अयं संयोगः यत् यदा देशस्य स्वतन्त्रतायाः अमृतकाले आगामि 25-वर्षीय योजनायै कार्यं प्रचलति, तदा एव भारतीय दूरसञ्चार नियामक प्राधिकरणस्य अपि 25 वर्षाणि अभवन्। आपकी संस्था ने 25 साल पूरे किए हैं, तब देश आजादी के अमृत काल में अगले 25 वर्षों के रोड मैप पर काम कर रहा है, नए लक्ष्य तय कर रहा है। थोड़ी देर पहले मुझे देश को अपना खुद से निर्मित 5G टेस्ट बेड राष्ट्र को समर्पित करने का अवसर मिला है। ये टेलीकॉम सेक्टर में क्रिटिकल और आधुनिक टेक्नोलॉजी की आत्मनिर्भरता की दिशा में एक अहम कदम है। प्रधानमन्त्रिणा नरेन्द्र मोदिना भारतीय दूरसञ्चार नियामक प्राधिकरणस्य रजत जयन्त्यावसरे पत्रालेखीय मुद्रा एका प्रख्यापितं। तेन प्रोक्तं यत् देशः 5GI रूपे 5G मानकं निर्धारितमस्ति, तत्तु देशस्य कृते अत्यन्तः गौरवास्पदः विषयः। देश के युवा साथियों को, रिसर्चर्स और कंपनीज को आमंत्रित करता हूं कि वो टेस्टिंग फैसिलिटी का उपयोग 5G टेक्नोलॉजी के निर्माण के लिए करें। विशेष रूप से हमारे स्टार्टअप्स के लिए अपने प्रोडक्ट टेस्ट करने का ये बहुत बड़ा अवसर है। यही नहीं, 5GI के रूप में जो देश का अपना
5G स्टैंडर्ड बनाया गया है, वो देश के लिए बहुत गर्व की बात है। असम प्रदेशे भीषण जलौघ दुष्प्रभावेन राज्यस्य 20 जनपदेषु प्रायशः 2 लक्षाधिकाः जनाः दुष्प्रभाविताः। जलौघात् प्रायः 6 जनाः मृत्युमुपगताः। कच्छार जनपदे च 6 जनाः लुप्ताः सन्ति। जलौघात् प्रायशः 6,000 गृहाणि जले निमग्नानि जातानि। प्रायशः 63,000 जलौघ दुष्प्रभाविताः जनाः साहाय्यस्थलेषु सम्प्राप्ताः। जनपद प्रशासनेन सर्वसम्भवं साहाय्यं प्रदीयते। राज्यापत्मोचनबलस्य नैकानि दलानि साहाय्योद्धारकार्येषु सजवं संलग्नानि सन्ति। बेंगलुरुनगरे अतिवृष्टिकारणेन विभिन्नस्थलेषु जलस्य एकत्रीकरणस्य स्थितिः समुत्पन्ना। नगरस्य मुख्यमार्गेषु जलैकत्रीकरणेन वाहनानां सञ्चलने समस्याः अभवन्। विभिन्नस्थलेषु वृष्टिजलं गृहेषु प्रविष्टं, येन जनानां कृते समस्याः अभवन्। भारतीय ऋतुविभागेन कर्णाटक, तमिलनाडु, केरलराज्येषु अपि अतिवृष्टेः भविष्यवाणी कृता। महिला विश्व मुष्टामुष्टि प्रतिस्पर्धायां मालिकायाम् उपान्त्यचक्रस्य कृते स्पर्धा अद्य भविष्यति। भारतीय क्रीडिकाः निकहत जरीन, मनीषा, परवीन हुड्डाः च निर्णायकचक्रे स्थानं प्राप्तुं प्रयत्नं करिष्यन्ति। ISSF कनिष्ठ विश्वचषक स्पर्धा मालिकायां भारतीय क्रीडकानां भद्रतरं प्रदर्शनम्। मनु भाकर, ईशा सिंह, रिदम सांगवान इत्येतासां दलं 25 मीटर पिस्टल दलीय स्पर्धायां स्वर्णपदकं प्राप्तवत्। IPL स्पर्धा मालिकायाम् अद्य कोलकाता नाइट राइडर्स लखनऊ सुपर जायंट्स इत्यनयोः दलयोर्मध्ये स्पर्धा मुम्बय्यां DY पाटिल क्रीडाङ्गणे समायोजयिष्यते। साम्प्रतं यावत् IPL स्पर्धा मालिकायां लखनऊ सुपर जायंट्स इत्यस्य दलस्य प्रदर्शनम् उत्कृष्टमस्ति। तत्रैव यदि कोलकाता नाइट राइडर्स इति दलं स्पर्धा इयं न जेष्यते तर्हि स्पर्धा मालिकातः बहिर्भविष्यति। IPL 20-22 इत्येतस्यां क्रिकेट स्पर्धा मालिकायां गतरात्रौ समायोजिते द्वन्द्वे सनराइजर्स हैदराबाद इति दलेन मुम्बई इंडियंस दल 3 धावनाङ्कैः पराजितम्। एतद् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।